नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे चतुर्दशः पाठः। फेब्रुवरी मासस्य 27 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। भूषणसारस्य धात्वर्थप्रकरणे काश्चन कारिकाः अस्माभिः अधीताः। तत्र फलव्यापारयोर्धातुः आश्रयेत तिङस्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति प्रथमा कारिका। यत्र विस्तृतः विचारः कृतः कौण्डभट्टेन। धातुः फलस्य व्यापारस्य च वाचकः, तिङः फलव्यापारयोराश्रयाणां वाचकाः, अर्थात् फलाश्रयस्य कर्मणः व्यापाराश्रयस्य च कर्तुः वाचकाः तिङ् प्रत्ययाः। तत्र फले व्यापारः प्रधानं, फलनिरूपितं प्राधान्यं व्यापारे विद्यते। तिङर्थाः कर्तृकर्मसङ्ख्याकालाः विशेषणीभूताः। तिङर्थः कर्ता धात्वर्थव्यापारस्य विशेषणं, तिङर्थः कर्म धात्वर्थफले विशेषणं, तिङर्थसङ्ख्या तिङर्थकर्तरि तिङर्थकर्मणि वा विशेषणं, तिङर्थकालः धात्वर्थव्यापारे विशेषणम् इत्येवं परस्पर सम्बन्धं निरूप्य व्यापारमुख्यविशेषकः शाब्दबोधः वैयाकरणसिद्धान्तः इति प्रथमकारिकया प्रतिपादितं। तत्र कथं तिङाम् आश्रयवाचकत्वं कर्तृकर्मणि तिङर्थः इत्यंशः कारिकायाम् अनुक्तोऽपि कौण्डभट्टेन सम्यक् विचारितः। एवमेव तिङर्थसङ्ख्यायाः कुत्र विशेषणम् अर्थात् प्रथमान्तपदार्थे कर्तरि विशेषणं प्रतिपादयतां नैयायिकानां मतं निराकृतम्। एवञ्च तिङर्थकालस्य व्यापारविशेषणत्वमपि प्रतिपादितम्। ततः फलव्यापारयोस्तत्र फले तङ्यक्चिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम्। कर्ता कर्म इत्युभयमपि तिङ्प्रत्ययेन उच्यते इत्युक्तम्। तत्र कुत्र कर्ता उच्यते कुत्र च कर्मवाचकत्वम् इति प्रश्ने तङ् यक् चिन् इत्येता न केवलम् एतादृशाः ये कर्मार्थे विशिष्य सूत्रेण विहिताः, यथा भावकर्मणोः इति आत्मनेपदं, चिन्भावकर्मणोः सार्वधातुके यक् इत्येते सर्वेपि फलव्यापारयोः मध्ये फले आश्रयान्वयं द्योतयन्ति। एते द्योतकाः न तु वाचकाः, कर्मद्योतकाः। यगादयः कर्मद्योतकाः, एवं शमादयः शप् श्नं श्ना इत्यादयः विकरणप्रत्ययाः कर्तरि विशिष्यविहितत्वात् कर्तृद्योतकाः इति औत्सर्गिकः नियमः उक्तः। उत्सर्गोऽयं कर्मकर्तृविषयादौ विपर्ययात् तस्माद् यथोचितं ज्ञेयं द्योतकत्वं यथागमम्। एषः तु केवलम् औत्सर्गिकः नियमः न तु सार्वत्रिकः। यतोहि कर्मकर्तृविषयादौ यत्र कर्मकर्तरि प्रयोगः कर्मवत् कर्मणा तुल्यक्रियः इत्यनेन कर्मणः कर्तृत्वेन विवक्षायां कर्मस्थक्रियाणां कर्मवद्भावः विधीयते। यथा पच्यते ओदनः स्वयमेव, भिद्यते काष्ठं स्वयमेव इत्यादिषु तत्र कर्तरि कर्तृवाचकत्वेपि तिङां कर्तृवाचकत्वेपि कर्मवद्भावेन यक् चिण् इत्यादयः श्रूयन्ते। अतः औत्सर्गिकतया ते कर्मद्योतकाश्चेदपि तादृशस्थलेषु कर्तृद्योतका एव भवन्ति। एवमेव क्रमादमुं नारदैत्यबोधिसः इति कर्तरि चिण् अपि दृश्यते। दीपजनबुध इति विशेषविहितत्वात् कर्तरि चिण् विधीयते। अतः तत्रापि अयं नियमः न पालितः।
अतः उत्सर्गोऽयं कर्मकर्तृविषयादौ विपर्ययात् यथोचितं यथागमं द्योतकत्वं ज्ञेयं प्रसङ्गम् अनुसृत्य शास्त्रं च अनुसृत्य द्योतकत्वं ज्ञेयम् इति वाक्यार्थः उक्तः। पुनश्च इदानीं व्यापारः फलव्यापारौ धात्वर्थः इति प्रतिज्ञातम् आदावेव। तत्र व्यापारस्य वाचकत्वं कथम् इति प्रश्ने इयं कारिका उच्यते। व्यापारो भावना सैवोत्पादना सैव च क्रिया कृण्यो कर्मकतापत्तेर्न हि यत्नोऽर्थयिष्यते इति कारिका। व्यापारः भावना सैव उत्पादना सैव च क्रिया इति प्रथमार्थः। कृण्यः अकर्मकतापत्तेः न हि यत्नः अर्थः इष्यते इति द्वितीयार्थः। तत्र प्रथमार्थः अस्माभिः अधीयमानः अस्ति। तत्र अस्यां कारिकायां मतद्वयस्य निराकरणं क्रियते भट्टोजिदीक्षितैः। मीमांसकेषु प्राभाकराणां मतं लडाद्यन्ते भावना अवाच्या। यत्र लिङ्गर्थः विद्यते तत्रैव भावनायाः वाच्यत्वं तत्रापि तिङ्वाच्यत्वमेव, अर्थात् आख्यातार्थः भावना इत्येव। तदपि लिङ्लकारे एव। लडादिषु लकारेषु भावना सर्वथापि अवाच्या, प्रकृत्या वा प्रत्ययेन वा भावना अवाच्या इति केषाञ्चन मतं। तथैव नैयायिकानां मतं लाघवात् कृतेरेव वाच्यत्वं न तु व्यापारस्य। फुत्कारादीनां व्यापाराणां वाचकत्वं नास्ति। तत्तद्रूपेण शक्यतावच्छेदकत्वस्वीकारे गौरवात् लाघवात् कृतित्वमेव शक्यतावच्छेदकम् इति स्वीकरणीयम् इति नैयायिकाः। एतन्मतद्वयमपि अधुना निराक्रियते। भावना वाच्यैव, सा च भावना धातुवाच्या न तिङ्वाच्या इति द्वयमपि साधयितुं प्रवृत्ताः भट्टोजिदीक्षिताः। तत्र प्रथमार्थेन उच्यते व्यापारो भावना सैवोत्पादना सैव च क्रिया। व्यापारः भावना उत्पादना क्रिया इति एताः सर्वाः अथवा एते सर्वेपि शब्दाः समानार्थकाः। अतः सर्वविधोऽपि व्यापारः आत्मनिष्ठः कृतिरूपः, शरीरनिष्ठः फुत्कारादिरूपः इति सर्वोऽपि व्यापारः वाच्य एव इत्युच्यते। अपि च अत्र प्रत्येकं पदार्थस्य यः सूक्ष्मः भेदः तदपि प्रदर्शितः। क्रियते क्रमिकोत्पत्त्या अवयवानाम् इति क्रिया, एवम् उत्पाद्यते इति उत्पादना इति शब्दः। भावना भवितुः भवनानुकूला भावना इत्येवं सर्वोऽपि अंशः अनेन साधितः। अत एव कौण्डभट्टेन पूर्वमेव प्रथमकारिकायामेव उक्तं व्यापारस्तु भावनाभिधा साध्यत्वेन अभिधीयमाना। उत्पाद्यते इत्यनेन साध्यत्वं गम्यते, साध्यत्वेन अभिधीयमाना क्रिया इति। अपि च एवं विवरणदर्शनात् पचति इत्यस्य पाकानुकूला भावना, पाकानुकूला उत्पादना, पाकानुकूला क्रिया इत्यादि विवरणदर्शनात् एते सर्वेपि व्यापाराः वाच्याः एव इति अनया कारिकया उच्यते। अपि च नैयायिकानां लाघवात् कृतेरेव वाच्यत्वं स्वीकरणीयं न तु व्यापारस्य इति यो वादः, तत्रापि दोषप्रदर्शनं क्रियते। यद्यपि कृतित्वस्यैव वाच्यत्वं स्वीक्रियते, कृतेरेव वाच्यत्वं, तथापि रथो गच्छति इत्यादिषु प्रयोगेषु दोषः भवति। यतोहि अचेतनः रथः, तस्मिन् नास्ति कृतिः। तथा सति कथं शाब्दबोधः इति चेत् तत्र नैयायिकैरुच्यते तत्र व्यापारे लक्षणा आश्रीयते। एवञ्च जानाति इत्यादिषु कथम् इति चेत् तत्र तु आश्रये लक्षण, आश्रयत्वे लक्षण इत्येवं लक्ष्यतावच्छेदकानां गुरुत्वम् अङ्गीक्रियते नैयायिकैः। तत्र वैयाकरणानां वादः शक्तिर्वा भवतु लक्षणा वा भवतु उभयमपि पदपदार्थसम्बन्धरूपं। तत्र शक्यतावच्छेदकं गुरुभूतं न भवेत्, लक्ष्यतावच्छेदकं तु गुरुभूतं भवितुमर्हति इत्येवं वैषम्ये किमपि प्रमाणं नास्ति। अतः शक्यतावच्छेदकं व्यापारत्वमेव शक्यतावच्छेदकं तत्तद्रूपेण सर्वेपि अवान्तरव्यापाराः प्रतीयन्ते इति स्वीकरणीयम्
इति वैयाकरणानां सिद्धान्तः। अपि च नैयायिकैः अपरमुच्यते पचति इत्यस्य पाकं करोति इति यत्नार्थककरोतिना विवरणं दीयते। Please excuse me for just one moment. I'll be back. यत्नार्थककरोतिना विवरणदर्शनात् यत्नः नाम कृतिरेव आख्यातार्थः इति स्वीकरणीयम् इति नैयायिकानां मतं। किन्तु कृण्यः यत्नार्थकत्वे अपि प्रमाणं नास्ति। यतोहि रथः गमनं करोति, बीजम् अंकुरं करोति इति अचेतनेष्वपि वस्तुषु कृण्यः प्रयोगः दृश्यते एव। अतः कृण्यः केवल यत्नार्थकत्वे, यत्नशब्देन अत्र कृतिः उच्यते, तदर्थकत्वे मानाभावात् सर्वविधोऽपि व्यापारः वाच्य एव इति उच्यते वैयाकरणैः। किञ्च भावनायाः अवाच्यत्वे कर्मत्वं दुर्वचम्। यदि मीमांसकमतानुगुणं भावना अवाच्या लडादिषु इत्युच्यते तर्हि कर्मत्वं दुर्वचम्। कर्म नाम किम् इति निर्वक्तुमेव न शक्यते। किमर्थम्? धात्वर्थफलाश्रयत्वस्य तत्त्वे घटं भावयति इत्यत्र इव घटो भवति इत्यत्रापि द्वितीया स्यात् इत्यापत्तिः। यदि मीमांसकमतानुसारेण भावना अवाच्या, लडादिषु भावनायाः वाच्यत्वमेव नास्ति, तर्हि कर्मत्वं नाम किम् इति वक्तुं न शक्यते। यदि धात्वर्थफलाश्रयत्वं कर्मत्वम् इति तैः उच्यते, धात्वर्थः फलमात्रं, तदाश्रयत्वं कर्मत्वम् इति यदि उच्यते तर्हि किं भवति? घटं भावयति इति प्रयोगः निजन्तः। घटः भवति, घटं भावयति इति निजन्तप्रयोगः। तत्र धात्वर्थः फलं नाम उत्पत्तिः, भूधात्वर्थः उत्पत्तिः, उत्पत्त्याश्रयत्वेन घटस्य कर्मत्वम् अस्ति। कुम्भकारः घटं भावयति। घटो भवति इत्यत्रापि भूधातोरर्थः उत्पत्तिः, तदाश्रयत्वेन घटः कर्म। अतः यथा घटं भावयति इत्यत्र घटस्य कर्मत्वात् द्वितीया विभक्तिः, एवं घटो भवति इत्यत्रापि द्वितीया विभक्तिरेव स्यात्, न तु प्रथमा विभक्तिः इत्यापत्तिं दर्शयति। वस्तुतः कथम् अत्र निर्वाहः अस्मन्मते इति चेत्, अर्थात् वैयाकरणमते घटो भवति इत्यत्र घटस्य कर्तुरीप्सिततमं कर्म इति कर्मत्वं यद्यस्ति, तर्हि तथापि स्वतन्त्रः कर्ता इत्यनेन कर्तृत्वं भवति। अतः परया कर्तृसंज्ञया कर्मसंज्ञा बाध्यते इति वक्तव्यम्। यद्यपि उत्पत्तिः धात्वर्थः, उत्पत्तिरूपं फलं धात्वर्थः इति स्वीक्रियते, तदा फलाश्रयत्वेन कर्मत्वे सत्यपि स्वतन्त्रः कर्ता इत्यनेन कर्तृत्वमपि भवति। तत्र कर्तृसंज्ञाविधायकं परसूत्रं स्वतन्त्रः कर्ता इति, इट्स् 1455, whereas karma is 1449. एवञ्च परत्वात् परया कर्तृसंज्ञया कर्मसंज्ञा बाध्यते, तथा च कर्तृसंज्ञा एव भवति न तु कर्मसंज्ञा इति सिद्धान्तः, वैयाकरणसिद्धान्ते एवं वक्तुं शक्यते। किन्तु तत्र किं निर्णायकं? स्वातन्त्र्यं नाम किम् इत्येव प्रश्नः। स्वतन्त्रः कर्ता इत्युच्यते, स्वातन्त्र्यं नाम किम्? वैयाकरणमते स्वातन्त्र्यं नाम धात्वर्थव्यापाराश्रयत्वं। धात्वर्थः यः व्यापारः तदाश्रयत्वं कर्तृत्वम् अथवा स्वातन्त्र्यं, तदेव च कर्तृत्वम् इति वैयाकरणैरङ्गीक्रियते। अत एव वस्तुतः स्वतन्त्रः कर्ता इत्यनेन स्वातन्त्र्यं, वस्तुतः स्वातन्त्र्यस्य अभावे अपि, यथा स्थाली पचति और असिष्ठिनति, एतादृशेषु वस्तुतः स्वातन्त्र्यं नास्त्येव। स्थाल्याः वा असेः वा स्वातन्त्र्यं नास्ति। They cannot independently carry out any
kriya. A sthali, a vessel, cannot on its own undertake a cooking action, nor can a sword cut by itself. तत्वंगी क्रियते तथापि कथं तस्य कर्तृत्वं साध्यते वैयाकरणैः धात्वर्थव्यापाराश्रयत्वं स्थाल्याः यः व्यापारः स एव प्रधानः धात्वर्थः इति विवक्षा. So that is how we do vivakshatah karakani bhavanti. So the vivaksha there, the focus there is on the vyapara of the sthali, which itself is intended as the vyapara of the dhatu. Tadashrayatvat kartrutvam ityuchyate natu vastutah swatantriyana. So we define the Vaiyakarana siddhante swatantriyam nama dhatvartha vyaparashrayatvam eva. Atah tadashritam kartrutvam bhavati sarvasyapi evam ghato bhavati. Even though a pot cannot come into existence, spring into existence on its own, it is still karta because the vyapara of the ghata is vivakshita as the dhatvartha vyapara. Okay. मीमांसकमते इदानीं कथं भवति? मीमांसकमते यदि भावना अवाच्य तर्हि कर्तृत्वं कथं भवति इति प्रश्नः. कर्तृत्वं नाम किम् इति तैः वक्तव्यम्. कृत्याश्रयत्वस्य कारकचक्रप्रयोक्तृत्वस्य वा घटादावभावात् धात्वर्थानुकूलव्यापाराश्रयत्वस्य च कारकमात्र अतिव्यापकत्वात्. See, the one definition which defines karta is the dhatvartha vyaparashrayatvam. So there are alternate definitions for kartritva. Okay. So for example, krityashrayatvam kartritvam ityuchyate. Kritihi nama yatnah. Tadashrayatvam kartritvam iti lakshanam kaishchid uchyate. Kintu tatha sati achetane ghate krityashrayatvam nasti. Since ghata is achetana, it is not the ashraya for kriti, and therefore it still cannot get kartra samya. So unless you have kartra samya, you cannot overrule the karma samya, right? So ghato bhavati ityatrapi dvitiyapattihi iti uktam. Dvitiyapattihi durvara kimartham anugata kartritvam. They should tell what is kartritva, right? So anugata kartritvasya tvanmate durvachatvena. Since you cannot define, you meaning you, the vadi, which is the mimamsaka. So nacha atra ghatasya kartritvena tatsamyaya karmasamyayaha badhat nadvitiya iti vachyam. Tat vaiyakarane ruchyate tadeva. Ghatasya kartritvena kartrasamyaya karmasamyayaha badhat dvitiya na bhavati iti uchyate. Anugata kartritvasya tvanmate durvachatvena. But to tell this, you have to define kartritva in swatantra karta. What is the karta which is intended? Okay. Tvanmate nama mimamsakamate durvachatvena. Asmakam mate dhatvartha vyaparashrayatvam kartritvam ityuchyate. Mimamsakamate katham kartritvam uchyate. Ghatasya kartritvam katham sadhyate. कृत्याश्रयत्वस्य कर्तृत्वे यदि कृत्याश्रयत्वं कर्तृत्वम् इत्युच्यते तर्हि अचेतने घटे कृत्याश्रयत्वं नास्ति. अतः तत्र द्वितीयापत्तिः तथैव तिष्ठति. अन्यदेकं लक्षणमस्ति कारकचक्रप्रयोक्तृत्वं कर्तृत्वं. कारकचक्रप्रवर्तकः कर्ता इत्युच्यते. He who makes all the other karakas act. Karaka chakra. Okay, so there are different karakas. You have the karana, adhikarana, apadana, sampradana, etc. He who brings together all the karakas and makes them act. Karaka chakra pravartakatvam athava prayoktutvam kartrutvam ityuchyate. Ghatetu tadapi nasti. Ghataha anyani karakani na prayojayati. A ghata cannot act on other karakas to make to bring about the kriya of bhavati. Atah krityashrayatvam ghate nasti, karakachakra prayoktutvam api nasti. There is one more possible definition. Dhatvarthanukula vyaparashrayatvam. Dhatvarthaha phalam tadanukulaha yaha vyaparaha tadashrayatvam kartrutvam iti vadamaha. The previous case was dhatvartha vyaparashrayatvam kartrutvam. Vaiyakarana mate dhatvarthaha yaha vyaparaha tadashrayatvam kartrutvam ityuktam.
एते वदन्ति धात्वर्थ अनुकूल व्यापाराश्रयत्वं धात्वर्थः नाम फलं फलानुकूलः यः व्यापारः तदाश्रयः कर्ता इति लक्षणं यदि उच्यते यदि धात्वर्थानुकूल व्यापाराश्रयत्वं कर्तृत्वं कारकमात्र अतिव्यापकत्वात् सर्वाणि कारकाणि एतादृशानि all the karakas are those which help the nishpatti of phala, that is a karaka, karoti iti karakam. So all karakas are those which directly or indirectly help or anukula for dhatvartha, which is phala nishpatti. Ataha dhatvarthanukula vyaparashrayatvam sarveshu karakeshu vidyate. Ataha sarvesham karakanam kartrutvam syat. Tattu neshyate. अतः अनुगत कर्तृत्वस्य दुर्वचत्वात् without bhavana being vachya you cannot define kartritva, without kartritva you cannot define karmatva. Okay, that is the argument. So we'll go back and read the moolam. किंच भावनायाः अवाच्यत्वे कर्मत्वं दुर्वचम् धात्वर्थ फलाश्रयत्वस्य तत्वे अर्थात् धात्वर्थ फलाश्रयः कर्म धात्वर्थ फलाश्रयत्वं कर्मत्वम् इत्युक्ते घटं भावयति इत्यत्र इव घटो भवति इत्यत्रापि द्वितीया स्यात्. You can define karma, but what happens, that karma will also apply for cases like ghato bhavati. न च अत्र घटस्य कर्तृत्वेन तत्संज्ञया कर्मसंज्ञायाः बाधात् न द्वितीया इति वाच्यम्. अनुगत कर्तृत्वस्य त्वन्मते दुर्वचत्वेन घटस्य अकर्तृत्वात्. So you cannot define the kartrutva accordingly. Why? कृत्याश्रयत्वस्य कारकचक्रप्रयोक्तृत्वस्य वा घटादौ अभावात्. So घटादौ अचेतनेषु वस्तुषु, that is why he takes an example of an achetana karta. Okay, in chetana karta, if the karta is chetana, say for example chaitraha bhavati or chaitraha gacchati, you can use one of these. You can say krityashrayatvam kartrutvam or karaka chakra prayoktritvam kartrutvam. Chetaneshu kartrishu etani lakshanani sangacchante, किन्तु अचेतनेषु कर्तृषु घटादिषु न सङ्गच्छन्ते. कृत्याश्रयत्वस्य कारकचक्रप्रयोक्तत्वस्य वा घटादावभावात् धात्वर्थानुकूल व्यापाराश्रयत्वस्य च कारकमात्र अतिव्यापकत्वात्. कारकमात्र means सर्वेषु कारकेषु. So in all karakas it is this lakshana dhatvarthanukula vyaparashrayatva applies to all karakas and not just karta, which means you would be defining all karakas as karta, which is obviously not intended. Okay, atra prashnaha, sorry I missed. Anugata kartrutvam in the previous case. So anugatam, shastranugatam kartrutvam. If you are going by the shastra saying kartrutvena कर्तृसंज्ञया कर्मसंज्ञायाः बाधात् परया कर्तृसंज्ञया कर्मसंज्ञा बाध्यते इति वक्तव्यं. तर्हि शास्त्रानुगुणं कर्तृत्वम् अथवा स्वातन्त्र्यं नाम किं, कर्मत्वं नाम किम् इति वक्तव्यं. कर्मत्वं नाम धात्वर्थ फलाश्रयत्वं कर्मत्वम् इत्युक्तं. स्वातन्त्र्यं नाम किम् इति वक्तव्यं. शास्त्रानुगुणं तदनुगत कर्तृत्वं शास्त्रानुगत कर्तृत्वं. सो स्वतंत्र, शास्त्र से स्वतंत्र कर्ता. व्हाट इज स्वातंत्र्य? Is it krityashrayatvam swatantriyam or karakachakra pravartakatvam kartrutvam? So those definitions will not hold good. Okay. Ataha bhavanayaha avacyatve karmatvam durvacham. You cannot define the karmatva or kartrutva. Apicha bhavanayaha avacyatve dhatunam सकर्मकत्व अकर्मकत्व विभागः उच्छिन्नः स्यात्. Also, if bhavana is avachya, if vyapara is not vachya, then the division of dhatus into sakarmaka and akarmaka will be lost. Sakarmakatva akarmakatva vibhagah uच्छिन्नः स्यात्. उच्छिन्नः नष्टः उन्मूलितः स्यात्. Should know what is sakarmaka, what is akarmaka. Okay, it's the technical definition of sakarmaka and akarmaka.
कः सकर्मकः धातुः कः अकर्मकः धातुः यत्र फलं व्यापारः इत्यनयोः वैयधिकरण्यं सः धातुः सकर्मकः. Okay, so the shastric definition of sakarmakatva is that dhatu. So dhatu has the phala and vyapara as its meanings. So where the phala and vyapara exist in two different adhikaranas, we call it as sakarmaka. उदाहरणार्थं पाचकः ओदनं पचति इति वाक्यं. तत्र पच धातुः सकर्मकः इत्युच्यते. कथम् इति चेत् पच धात्वर्थः फलं नाम विक्लित्तिः. विक्लित्तिः ओदने दृश्यते. ओदनः कर्म. धात्वर्थव्यापारः विक्लित्यनुकूलः व्यापारस्तु पाचके दृश्यते. सो फलम् ओदने व्यापारः पाचके इत्येवं फलव्यापारयोः वैयधिकरण्यं दृश्यते. अतः पच धातुः सकर्मकः. एवमेव बालकः फलं खादति इत्यस्ति. खाद् धातुः. तत्र गलबिलाधः संयोगः खाद् धातोः फलं. तत्तु फले, I mean the first phala is the paribhashika phala. So galabiladas samyogaha tu phale अथवा अन्नं खादति चेत् अन्ने दृश्यते. व्यापारस्तु तस्य मुखे स्थापन चर्वणादि व्यापारस्तु बालके दृश्यते. एवं फल व्यापारयोः वैयधिकरण्यात् खाद् धातुः सकर्मकः. करोति. कुम्भकारः घटं करोति. तत्र कृ धातुः. उत्पत्तिः फलम्. उत्पत्तिः घटे दृश्यते. So the act of being, springing into existence. व्यापारस्तु कुम्भकारे. एवं फलव्यापारयोः वैयधिकरण्यात् कृ धातुः सकर्मकः. अकर्मकधातुषु तु फलं व्यापारश्च उभयं समानाधिकरणम्. अर्थात् both phala and vyapara reside in the same adhikarana. फलव्यापारयोः समानाधिकरण्ये अकर्मकत्वम् इत्युच्यते. मनुष्यः जीवति इति प्रयोगः. जीव प्राणधारणे इति धातुः. तत्र प्राणधारणं फलं, तदनुकूलः व्यापारः. So to hold lives is the phala and all the internal mechanisms which operate to keep him alive. Ubhayamapi manushye eva drishyate. So there are no two separate adhikaranas for pranadharana and the vyapara. Ataha jivadhatuh akarmakah. Vardhate. Sasyam vardhate iti prayogah. Tatra vridh dhatuh. Vardhanam. So the growing, the effect of growing, say increasing in size, becoming taller or fatter or growing more leaves, etc. Tadanukula vyaparaha. And the vyapara, say maybe division of cells, which is required for vardhana. Ubhayamapi sasye eva drishyate. So both of them are seen in the sasya itself. Ataha vardhate iti akarmakah dhatuh. Ghataha asti. Asudhatuh satta. So the phala is satta, existence. Tadanukula vyaparaha. And the vyapara which helps it to maintain its existence. So both of them are in the ghata. Evam phalavyaparayoho samanadhikaranye akarmakatvam vaiyadhikaranye sakarmakatvam iti sakarmaka akarmaka vyavastha. Okay, so this is the vyavastha which we normally see. Now, यदि व्यापारः अवाच्यः तर्हि अयं विभागः कर्तुम् अशक्यः. स्वार्थफलव्यधिकरणव्यापारवाचकत्वं स्वार्थव्यापारव्यधिकरणफलवाचकत्वं वा सकर्मकत्वं भावनायाः वाच्यत्वम् अन्तरेण असम्भवी. So the definition itself. So phalavyadhikaranavyaparavachakatvam. So having vyapara different from the phala. Not just any phala different from any vyapara. Okay, it has to be swartha. So vyapara, because I mean the phala of pachadhatu is vyadhikarana from the vyapara of maybe vridhadhatu. Okay. So that is why we need that swartha. Swartham स्वार्थः यत् फलं स्वं नाम धातुः तेन धातुना यः अर्थः फलरूपः अर्थः उच्यते तादृश फल व्यधिकरण व्यापारस्य वाचकत्वं
तस्मिन् धातोः एव अस्ति, अतः तस्य धातोः सकर्मकत्वम्। अथवा स्वं नाम धातुः, स्वार्थः धात्वर्थः व्यापारः, स्वार्थः यः व्यापारः तद्व्यधिकरणफलवाचकत्वं वा सकर्मकत्वम्. Okay, so this is the definition of sakarmakatva. So that the dhatu expresses a vyapara which is existent in a different adhikarana than the phala expressed by the same dhatu. Okay, I mean, if you don't put that swartha, if you just say phala vyadhikarana vyapara vachakatvam, so some phala is always vyadhikarana from some vyapara, so all dhatus will be sakarmaka. अतः स्वार्थ इति योजनीयमेव. तथा सति फलम् अपि धात्वर्थः व्यापारोऽपि धात्वर्थः उभयोः वाच्यत्वं सिद्ध्यत्येव. स्वार्थफलव्यधिकरणव्यापारवाचकत्वं स्वार्थव्यापारव्यधिकरणफलवाचकत्वं वा सकर्मकत्वं भावनायाः वाच्यत्वमन्तरेण. So unless bhavana is vachya, you cannot, it is impossible to frame such a definition of what is sakarmaka. So you cannot even define what is sakarmaka unless bhavana is vachya. अन्यतमत्वं तत्वम् इति चेन्न एकस्यैव अर्थभेदेन अकर्मकत्व सकर्मकत्व दर्शनात्. अन्यतमत्वं तत्वं. So this is one thing which Shringagrahitaya. So Shringagrahitaya is something like Pariganana. You have a set of dhatus. So just point to each of them. So it is Shringagrahi Nyaya is again a Nyaya which we use. So when you cannot define a common feature between, say there are a set of cows, you want to select some cows, not based on any common attribute. You just randomly want to select some. So Shringagrahitaya, you just hold each one's horn and say, okay, this and this and this. I want these. Okay. So Shringagrahitaya sakarmakatvam arthat सकर्मकत्वेन अभिमताः यावन्तः धातवः ये ये धातवः सकर्मकत्वेन इष्टाः तावद् अन्यतमत्वं सकर्मकत्वं. Just being one of those, you just divide dhatus into two classes and say, okay, if it belongs to this class it is sakarmaka, if it belongs to the other class it is akarmaka. Parigananena yatha asmabhihi it anit ityadi kriyate. I mean, there are many things that we have to do by pariganana. So evam Shringagrahitaya kurmaha अन्यतमत्वं. So ye sakarmakatven abhimataha tad anyatamatvam sakarmakatvam iti vadamaha. We just make it into two classes. Iti chet na kimartham ekasyaiva arthabhedena akarmakatva sakarmakatva darshanat. So the same dhatu, depending on the meaning, could be sakarmaka or akarmaka. So it has to be defined based on the meaning, based on the artha, and not just based on the dhatu. You cannot simply say these dhatus are sakarmakas or these dhatus are akarmakas. Yatha ekasyaiva dhatoho arthabhedat ubhayatvam kadachit sakarmakatvam kadachit akarmakatvam. Yatha vah dhatuhu nadi vahati iti prayoge तस्य धातोः अकर्मकत्वं भारं वहति इति प्रयोगे तु सकर्मकत्वम्. अतः वह धातुः कस्मिन् गणे भवेत्. So if you put it into one of the ganas, you cannot have the other kind of prayoga. अतः एकस्यैव अर्थभेदेन अकर्मकत्व सकर्मकत्व दर्शनात्. So we cannot employ this Shringagrahitaya sakarmakatva nirdeshah. So you will have to define sakarmakatva based on the meaning, and that is not possible unless bhavana is vachya. Astu mastu sakarmakatva akarmakatva vibhagah. Kimartham avashyakam? Why do we even need the sakarmakatva akarmakatva vibhaga? Iti chet agre uchyate. Kutra? Okay. I thought it came here. Shastreshu sutreshu drishyate bahutra sakarmakatvam akarmakatvam va ashritya karyani kriyante vishishya pada nirdeshah akarmakacha ityanena akarmakat dhatoh atmane padam bahutra vidhiyate. There are 2 or 3 sutras which define atmane pada when the dhatu is akarmaka. Okay? And similarly the pada bheda is seen even when it is sakarmaka. कर्मणि च भावे च इत्यनेनापि कर्मणि कर्तरि इत्यादिषु भावे च अकर्मकेभ्यः धातुभ्यः भावे कर्तरि भवन्ति. परिशेषात् सकर्मकेभ्यः कर्मणि कर्तरि इत्येवं
avashyakameva. So the sakarmaka akarmaka vibhaga is avashyaka, and you cannot make that vibhaga unless bhavana is vachya. Tadetad abhisandhaya aha krinya iti. इदानीं कारिकायाः द्वितीयार्धः व्याख्यायते. कृन्यो कर्मकतापत्तेः न हि यत्नोऽर्थ इष्यते. कृन्यः अकर्मकतापत्तेः यत्नः अर्थः नेष्यते. अयं भावः व्यापार अवाच्यत्वपक्षे. यदि व्यापारः न वाच्यः तर्हि फलमात्रमर्थः इति फलितम्. Excuse me, I'll be back. Just one moment. अयं भावः व्यापार अवाच्यत्वपक्षे फलमात्रम् अर्थः इति फलितम्. अर्थात् धात्वर्थः केवलं फलं, व्यापारः न उच्यते, धात्वर्थः फलमेव. तथा च करोति इत्यादौ यत्नप्रतीतेः तन्मात्रं वाच्यम् अभ्युपेयम्. सो करोति इति यत्र प्रयोगः तत्र यत्नप्रतीतेः, यत्नः स्वकृतिः और व्हाट यू कॉल द आत्मनिष्ठ व्यापारः, तस्य प्रतीतिस्तु अस्ति. अतः तन्मात्रं वाच्यं, केवलं फलत्वेन यत्नः. सो द फल ऑफ करोति विल बी यत्न, एफर्ट. वाच्यम् अभ्युपेयम्. तथा च यति प्रयत्ने इतिवत् फलस्थानीय यत्नवाचकत्व अविशेषात् अकर्मकतापत्तिः उक्तरीत्या दुर्वारा. We have the धातु यतते. प्रयत्नं करोति इत्यर्थे यतते. तत्र प्रयत्नं करोति. So प्रयत्न, effort itself is the phala. सह धातुः फलस्थानीय यत्नवाचकत्वात्. So there the effort itself is the phala. So the effort in yatate, there is no other phala siddhi. Okay, so in all actions you achieve some phala, whereas in trying there is no phala. The effort itself is the phala, right? So when you say he tries, the yatna itself is the phala. फलस्थानीय यत्नवाचकत्व अविशेषात्. सो यदि कृ धातोरपि फलमात्रम् अर्थः, अर्थात् यत्नमात्रम् अर्थः, तर्हि तदविशेषात्
अकर्मकतापत्तिः उक्तरीत्या दुर्वारा. So as it was told just now, यदि व्यापारस्य वाचकत्वं नास्ति तर्हि सकर्मकत्व अकर्मकत्व भेदः निर्वक्तुम् अशक्यः. सकर्मकत्वं नाम किम् इति लक्षयितुमेव न शक्यते. फलमात्रम् अर्थः. अतः यथा यति प्रयत्ने इति धातुः अकर्मकः, एवमेव कृतिरूपा भावना वा व्यापाररूपा भावना वा अवाच्या इति प्राभाकरमते. Okay, so this is according to the प्राभाकरस् or the मीमांसकास्. So यतते इति यथा अकर्मकः तथा करोति इत्यपि अकर्मकः स्यात्. अत एव कृण्यः अकर्मकतापत्तेः न हि यत्नोऽर्थ इष्यते. तथा च न हि यत्नः इत्यत्र फलस्थानीयत्वेन इति शेषः. यत्नः अर्थः नेष्यते इत्युक्ते कृधातोः यत्नः अर्थः न इति न. It is not that कृधातु does not have yatna as its meaning. Yatna matram phalattvena arthaha na phalasthaniyattvena. Yatnaha phalasthaniyattvena neshyate apitu vyaparasthaniyattvena. Ataha krudhatoho yatnaha vyaparaha vachya ityuchyate. So it is not, you cannot say that bhavana is avachya. भावनायाः वाच्यत्वम् अङ्गीकर्तव्यम्. अन्यथा कृधातोः अकर्मकत्वापत्तिः. कृण्यः इति धातुमात्रोपलक्षणं. न केवलं कृधातोः, सर्वेषामपि धातूनां धातुमात्र उपलक्षणं. सो अत्र सर्वत्र मात्रं कार्त्स्न्ये. कार्त्स्न्यं नाम सर्वेषां धातूनाम् उपलक्षणम् इत्यर्थः. कृण्यः इति सर्वेषां धातूनामप्युपलक्षणं. सर्वेषामपि अकर्मकता सकर्मकता वा स्यात् इति भावः. So unless you accept vyapara as vachya, all the dhatus have to be categorized either as akarmakas or sakarmakas. You cannot make a distinction between them without the vyapara vachyatva. Yadi phalavvyadhikarana vyapara vachakatvam सकर्मकत्वम् इत्युच्यते, स्वार्थफलव्यधिकरणव्यापारवाचकत्वं, तर्हि तदभावेन व्यापारवाचकत्वं तु नास्त्येव. अतः सर्वेषां धातूनाम् अकर्मकत्वमेव स्यात्. अथवा फलवाचित्वं सकर्मकत्वं, केवलं फलवाचित्वं सकर्मकत्वम् इति यदि आश्रियते तर्हि सर्वेषामपि धातूनां सकर्मकत्वं. So either definition will not work, because if you take only phala as vachya, सर्वे धातवः सकर्मकाः अथवा सर्वे धातवः अकर्मकाः स्युः. सकर्मकत्व अकर्मकत्व विभागस्य उच्छेदः स्यात्. स च विभागः इष्यते यतोहि शास्त्रे एव उदश्चरः सकर्मकात् अकर्मकात् च इत्येवम् उभयविधोऽपि निर्देशः पाणिनिना इव कृतः. अतः सकर्मकत्व सकर्मक अकर्मक विभागः इष्टः. तत्तु भावनायाः अथवा व्यापारस्य वाच्यत्वं विना न सिद्ध्यति इत्येवं मतद्वयमपि निराकृतम्. So one thing he proved that bhavana is vachya, and the second, all kinds of bhavana or vyapara including kriti and also phutkaradi are vachya, na tu kevalam kritihi iti dvayamapi sadhitam. Athava. So Kaundabhatta offers an alternate explanation for the second half. Vyaparo bhavana ityardhena vyaparasya vachyatvam prasadhya. Vyaparo bhavana saivotpadana saivachakriya iti karikayaah purvardhena vyaparasya vachyatvam sadhitam. Sarvavidhasyapi vyaparasya क्रिया इत्युक्तायाः कृतेः तथा अन्येषां सर्वेषामपि व्यापाराणां वाच्यत्वम् अस्ति इति साधयित्वा फलांशस्यापि तत् साधयन्. फलं धात्वर्थः इत्यपि साधनीयं. फलव्यापारयोर्धातुः इति प्रतिज्ञातत्वात् तर्हि फलांशस्यापि तत् साधयन् नैयायिकाभ्युपगतं जानाति करोत्यादेः केवलज्ञान यत्नादि क्रियामात्रवाचित्वं दूषयति. Now there are Naiyayikas who hold a totally opposite view. Mimamsakanam mate,
लिंग भिन्न स्थले भावना अवाच्य इति वदन्ति अर्थात फलमात्रं वाच्यं भावना अवाच्य नैयायिकास्तु जानाति करोति इत्यादिषु धातुषु केवल ज्ञान यत्नादि क्रियामात्रवाचित्वं दे से फॉर सर्टेन क्रियास लाइक जानाति एंड करोति क्रियामात्रवाचकत्वं फलमेव नोच्यते केवलं व्यापारः उच्यते इति वदन्ति नैयायिकाभ्युपगतं जानाति करोत्यादेः केवल ज्ञान यत्नादि क्रियामात्रवाचित्वं दूषयति कृण्य इति so he says the second half that is kriyo कर्मकतापत्तेर् नहि यत्नोऽर्थ इष्यते इत्यत्र द्वेधा व्याख्यानं शक्यं पूर्वोक्तं यत्नः फलस्थानीयत्वेन नेष्यते अर्थात् व्यापारस्यापि वाच्यत्वम् अपेक्षितम् इति व्यापारस्य वाच्यत्व साधनार्थम् उपयोक्तुं शक्यम् अथवा फलस्यापि वाच्यत्वम् आवश्यकम् इति फलस्य वाच्यत्वं साधयितुमपि अयमेवार्थः उपयोक्तुं शक्यते कथम् अयं भावः फलांशस्य अवाच्यत्वे व्यापार एव धात्वर्थः स्यात् so if phala is avachya then only vyapara will be dhatvartha again the same problem I mean unless you have phala and vyapara separately you cannot separate sakarmaka and akarmaka with even if you have only phala or if you have only vyapara you cannot define what is sakarmaka and what is akarmaka tatha cha स्वार्थ फल व्यधिकरण व्यापार वाचित्वादि रूप सकर्मकत्वोच्छेदापत्तिः अतः व्यापार फलयोः उभयोः वाचकत्वे एव अयं विभागः प्रदर्शयितुं शक्यः सो फलम् अवाच्यं चेदपि विभागः न शक्यते व्यापारस्य अवाच्यत्वेपि न शक्यते न च कृण्यादौ सकर्मकत्व व्यवहारो भाक्तः इति नैयायिकोक्तं युक्तम् सो भाक्तः नाम लाक्षणिकः सो लक्षणा इत्यस्यैव भाक्तं भक्तिः इत्यपि व्यवहारः दृश्यते सो भाक्तं नाम लाक्षणिकम् इत्यर्थः सो इट्स वन फेवरेट टूल ऑफ नैयायिकास् एवरीवेयर सकर्मकत्व व्यवहारः लाक्षणिकः यद्यपि यत्नमात्रार्थकत्वं सो नैयायिकानां मते सर्वेषु धातुषु फलव्यापारयोः वाचकत्वम् अङ्गीकुर्वन्ति तथा च स्वार्थफलव्यधिकरण व्यापारवाचकत्वम् इत्यादि लक्षणं सङ्गच्छते कृ धातोः विषये तु नास्ति फलं तथापि लाक्षणिकः व्यवहारः इति कृत्वा सकर्मकत्वव्यवहारः इति वदन्ति तत्तु न युक्तम् न च कृण्यादौ सकर्मकत्वव्यवहारः भाक्तः इति नैयायिकोक्तं युक्तं व्यवहारस्य भाक्तत्वेपि कर्मणि लकार असंभवात् he says व्यवहारः to just call it sakarmaka or akarmaka you can use lakshana okay व्यवहारस्य भाक्तत्वेपि सकर्मकत्वव्यवहारः लाक्षणिकः भवितुमर्हति किन्तु तदाश्रित्य कार्याणि न भवन्ति कर्मणि लकार असंभवात् अत्र एकं दृष्टान्तं प्रदर्शयति न हि तीरे गंगापदस्य भाक्तत्वेपि द स्टैंडर्ड एग्जांपल फॉर लक्षणा गंगायां घोषः गंगापदस्य तीरे लक्षणा गंगातीरे घोषः इत्यर्थः एवं तीरे गंगापदस्य भाक्तत्वेपि अर्थात् गंगा शब्दस्य तीरे लाक्षणिकः अर्थः तीरम् इत्युच्यते अस्तु तीरस्य लाक्षणिकत्वं स्वीकर्तुं शक्यते किन्तु तेन स्नानादिकार्यं कर्तुं न हि शक्यं किन्तु तीरेण स्नानं कर्तुं तीरे स्नातुं शक्यते वा न शक्यते तदर्थं तु मुख्यः यः अर्थः गंगा प्रवाहः स एव आवश्यको भवति अतः व्यवहारः गंगायां घोषः इति व्यवहारे लक्षणया तीरार्थकत्वे स्वीकृते अपि मुख्यार्थस्य यत् कार्यं स्नानादिकरणत्वं तत्तु लाक्षणिके अर्थे न संभवति एवमेव कृञिधातोः सकर्मकत्वं लाक्षणिकम् इति व्यवहारे कृते अपि कर्मणि लकार असंभवात् मुख्यार्थम् आश्रित्य लकारादिविधानं यत् क्रियते तत्तु वस्तुतः सकर्मकत्वं विना न शक्यते तच्च सकर्मकत्वं फलस्य वाचकत्वं विना न संभवति एवञ्च न हि यत्नः इत्यत्र यत्नमात्रं नाम व्यापारमात्रं
इत्यर्थः। कृञः अकर्मकतापत्तेः न हि यत्नोऽर्थ इष्यते, नाम यत्नमात्रं व्यापारमात्रम् इत्यर्थः नेष्यते अकर्मकतापत्तेः। फलस्य अवाच्यत्वे अकर्मकत्व सकर्मकत्व विभागः न सिद्ध्यति इत्यतः फलस्यापि वाचकत्वम् आवश्यकं, व्यापारस्यापि व्याचकत्वम् आवश्यकम् इत्येवम् अस्याः कारिकायाः व्याख्यानं समाप्तम्। व्यापारो भावना सैवोत्पादना सैव च क्रिया। भावना उत्पादना क्रिया इत्यादिभिः पदैः उच्यमानः सर्वविधोऽपि व्यापारपदवाच्यः स च धातुना वाच्यः, वाच्यार्थः, न तु अवाच्यः। कृञः अकर्मकतापत्तेः न हि यत्नोऽर्थ इष्यते, किञ्च फलव्यापारयोः उभयोः वाचकत्वे एव सकर्मकत्व अकर्मकत्व विभागः सिद्ध्यति। भावना अवाच्य इति वदतां मीमांसकानां मते वा जानाति करोत्यादिषु लक व्यापारमात्रं वाच्यं फलम् अवाच्यम् इति वदतां नैयायिकानां मते वा सकर्मकत्व अकर्मकत्व विभागः न सिद्ध्यति. So to establish the distinction between sakarmaka and akarmaka, you have to accept that both phala and vyapara are vachya for all dhatus in all lakaras. Okay, स एव वैयाकरण सिद्धान्तः। किञ्च तत्र व्यापार शब्देन भूतकारादि शरीरनिष्ठः व्यापारः, कृतिरूपः आत्मनिष्ठः व्यापारः इति सर्वोऽपि गृह्यते इत्यपि वैयाकरण सिद्धान्तः। Any questions? So we have finished the fifth karika. Vyaparo bhavana saivotpadana saiva cha kriya. Nyo karmakatapatter nahi yatnortha ishyate. कारिकाः पठामः। फणिभाषितभाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते। फलव्यापारयोर्धातुः आश्रयेतु तिङस्मृताः। फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणम्। फलव्यापारयोस्तत्र फले तङ्यक्षिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम्। उत्सर्गोऽयं कर्मकर्तृविषयादौ विपर्ययात् तस्माद्यथोचितं ज्ञेयं द्योतकत्वं यथागमम्। व्यापारो भावना सैवोत्पादना सैव च क्रिया। कृञो कर्मकतापत्तेर्न हि यत्नोऽर्थ इष्यते, किन्तु उत्पादनमेवातः कर्मवत्स्याद्यगाद्यपि। कर्मकर्तर्यन्यथा तु न भवेत् तदृशेरिव। निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते, न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः। तस्मात् करोतिर्धातोः स्याद् व्याख्यानन्नत्वसौ तिङाम्। पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि। किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि। किञ्च क्रियावाचकतां विना धातुत्वमेव न। सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत् पाठमात्रेण युक्तमित्याकरे स्फुटम्। धात्वर्थत्वं क्रियात्वं चेद्धातुत्वं च क्रियार्थता। अन्योन्यसंशयस्पष्टस्तस्मादस्तु यथाकरम्। अस्त्यादावपि धर्म्यंशे भाव्येऽस्त्येव हि भावना। अन्यत्राशेषभावात्तु सा तथा न प्रकाशते। फलव्यापारयोरेकनिष्ठतायामकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः। आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथा शास्त्रे सघन्यादिष्वपि क्रमः। साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना। सिद्धभावस्तु यस्तस्याः सघन्यादिनिबन्धनः। सम्बोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः। धातुसम्बन्धाधिकारनिष्पन्नमसमस्तनन्य तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं। साधुत्वमष्टकस्यास्य क्रिययैवावधार्यताम्। यदि पक्षेऽपि वत्यर्थः कारकञ्जनन्यादिषु अन्मेति त्यज्यतां तर्हि चतुर्थ्या स्पृहि कल्पना। अविग्रहागतादिस्था यथा ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत् कृतपूर्व्यादिषु स्थिता। कृत्वोऽर्थाः
गत्वा तु मुन्वत्स्युरिति चेत् सन्ति हि क्वचित् अतिप्रसङ्गो नोद्भाव्योऽभिधानस्य समाश्रयात् भेद्यभेदकसम्बन्धोपाधिभेदनिबन्धनम् साधुत्वं तदभावेऽपि बोधो नेह निवार्यते श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते. So the next class is on Thursday, which is 2nd March.